नमः सर्वेभ्यः अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। इदानीम् अनुवर्तयामः। गतवर्गे द्रव्यस्य निरूपणं पदार्थस्य निरूपणं कृतम्। इदानीं गुणानां विभजनम् अस्ति, गुणप्रकरणं। तर्हि अत्र रूपरसगन्धस्पर्शसंख्या परिमाणपृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्माधर्म संस्काराः 24 गुणाः इति अत्र 24 गुणाः उक्ताः। तर्हि इदानीं दीपिकायां किं दत्तम् इति पश्यामः। गुणान् विभजते रूपेति, तर्हि रूपरसगन्ध इत्यादयः। द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः गुणत्वजातिमत्वात् जातिमान् वा ननु लघुत्व मृदुत्व कठिनत्वादीनां विद्यमानत्वात् कथं 24 गुणाः इति चेत् न लघुत्वस्य गुरुत्वाभावरूपत्वात् मृदुत्व कठिनत्वयोः अवयवसंयोगविशेषरूपत्वात्। तर्हि इदानीं गुणस्य निरूपणम् इत्युक्ते तत्र के गुणाः सन्ति इति अत्र उच्यमानमस्ति। तत्र 24 गुणाः उल्लेखिताः, रूपरसगन्धस्पर्श इत्यादयः। तर्हि अत्र गुणस्य लक्षणम् उक्तमस्ति, द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः इति, अथवा गुणत्वजातिमान् वा इति लक्षणमत्र उक्तमस्ति। तर्हि द्रव्यकर्म भिन्नत्वे सति सामान्यवत्वम् इति अत्र लक्षणमस्ति। द्रव्यकर्म भिन्नत्वम् इति गुणः द्रव्यात् भिन्नः अस्ति, कर्मणः भिन्नः अस्ति गुणः। अनन्तरं गुणे गुणत्वजातिः वर्तते, अतः तत्र सामान्यवान् गुणः इति दलद्वयं तत्र दत्तमस्ति गुणस्य लक्षणे। तर्हि इदानीं केवलं द्रव्यकर्म भिन्नत्वम् इति एव वयं वदामः चेत् तत्र किं भवति? केवलं द्रव्यकर्म भिन्नत्वम् इति एव वदामः, तर्हि किं भवति तत्र? द्रव्यकर्म भिन्नम् इति वदामः चेत् यत्किमपि भवितुम् अर्हति न तत्र? इत्युक्ते अन्ये पदार्थाः अपि भवितुम् अर्हति, यत्र समवायः विशेषः अन्ये अपि भवितुम् अर्हति। अन्ये अपि द्रव्याणि ये सन्ति, यानि सन्ति, अन्यानि द्रव्याणि न, अन्यपदार्थः, क्षम्यतां, पदार्थः मनसि पदार्थः, द्रव्यपदार्थः, अन्यपदार्थः अपि भवितुम् अर्हति। अतः तत्र अन्यत् दलमपि दातव्यं। सामान्यवान् गुणः इति वयं वदामः चेत् तर्हि सामान्यत्वम् इत्युक्ते जातिः केवलं द्रव्ये कर्मणि गुणे एव जातिः भवति। तर्हि इदानीं द्रव्यकर्म भिन्नत्वम् इति वयम् उक्तवन्तः, अपि च जातिः अपि वर्तते इति वयं वदामः चेत् तर्हि गुणे एव तादृशं भवितुमर्हति। यतोहि जातिः तु अन्यत्र नास्ति, द्रव्यकर्मगुणान् विहाय अन्यत्र जातिः नास्ति इति कृत्वा अतिव्याप्तिः न भवति। केवलं सामान्यवान् गुणः इति वयं वदामः चेत् द्रव्ये कर्मणि अपि अतिव्याप्तिः भवितुमर्हति, यतोहि द्रव्यत्वजातिः अस्ति, कर्मणि कर्मत्वजातिः वर्तते, अतः द्वितीयदलमपि दातव्यम्। अनन्तरं गुणत्वजातिवान् वा जातिः तु द्रव्यगुणकर्म तद् न मया न उक्तम् इदानीम्, एकक्षणम्। एवं वा, अस्तु। प्रथमलक्षणमस्ति द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः इति, तदेव इदानीम् उच्यमानम् अस्ति। सामान्यवान् इत्युक्ते जातिः एव किल तत्र? जातिमान् गुणः, गुणे जातिः वर्तते इति।
परन्तु तत्र पदार्थेषु सामान्यमपि अस्ति किल, अन्यः पदार्थः सामान्यः अपि अस्ति किल। द्रव्यगुणकर्म सामान्य इति उक्तत्वात् सामान्य इत्युक्ते जातिः अस्ति। तर्हि सामान्यवान् गुणः इति कथं वदामः? न, जातिः कुत्र कुत्र भवति इति चेत् द्रव्ये भवति जातिः, कर्मणि भवति जातिः, गुणे भवति जातिः। सामान्यवान् गुणः इति चेत् गुणे जातिः भवति इत्यर्थः। यदा रूपे रूपत्वं, रूपे रूपत्वम् इति तत्र जातिः वर्तते, रसे रसत्वं, संयोगे संयोगत्वम् इति गुणे सर्वत्र जातिः वर्तते। अतः सामान्यवान् गुणः इत्युक्ते जातिः वर्तते गुणे इति अर्थः। अथवा तत्र गुणत्वजातिमान् वा इत्युक्ते तत्र गुणत्वम् इति जातिः यस्मिन् वर्तते सः गुणः इति। तत्र सामान्यवान् गुणः इति यथा उक्तं तथैव अत्र गुणत्वजातिमान् इति अस्ति चेत् भिन्नरीत्या लक्षणं वक्तुम् इच्छामः चेत् इत्युक्ते तत्र केवलम् एकेन वयं वक्तुं शक्नुमः, एकेन दलेन वक्तुं शक्नुमः गुणत्वजातिमान् गुणः इति वदामः चेत् तादृशं यत्र गुणत्वम् इति जातिः वर्तते इति वदामः चेत् गुणत्वम् इति जातिः अन्यत्र कुत्रापि नास्ति। सत्यं। अस्तु, ननु लघुत्व मृदुत्व कठिनत्वादीनां विद्यमानत्वात् कथं 24 गुणाः इति चेत् न। तर्हि इदानीं पूर्वपक्षी पृच्छति, भवान् तु 24 गुणाः इति भवान् उक्तवान्, सिद्धान्ति रूपरसगन्ध इत्यादिकं भवान् उक्तवान्, परन्तु तत्र इतोपि गुणाः सन्ति खलु, यथा लघुत्वं मृदुत्वं कठिनत्वम् इति गुणाः अपि सन्ति खलु। तर्हि कथं केवलं 24 गुणाः इति भवान् वदति इति पृच्छति पूर्वपक्षी। तर्हि सिद्धान्ती वदति लघुत्वस्य गुरुत्वाभावरूपत्वात्। वस्तुतः लघुत्वम् इत्युक्ते गुरुत्वस्य अभावः, गुरुत्वम् इति गुणः तु मया योजितः अस्ति 24 गुणेषु, अतः लघुत्वम् इत्युक्ते किमपि नास्ति, गुरुत्वस्य अभावः एव लघुत्वम् इति वदति। तर्हि अग्रे मृदुत्वकठिनत्वयोः का गतिः इति चेत् मृदुत्वकठिनत्वयोः अवयवसंयोगविशेषरूपत्वात् तत्र संयोगः इति एकः गुणः योजितः अस्ति 24 गुणेषु। तर्हि मृदुत्वम् इत्युक्ते कश्चन विशेषसंयोगः एव मृदुत्वम्, अपि च कठिनत्वम् इत्युक्ते अपि संयोगस्य विशेषः एव। अतः संयोगः इति गुणः योजितः इति कृत्वा तादृशसंयोगः विशिष्टः संयोगः वर्तते चेत् मृदुत्वम् इति वयं वदामः, विशिष्टः संयोगः वर्तते चेत् कठिनत्वम् इति वयं वदामः, तावदेव। अतः एव केवलं 24 गुणाः इति मया उक्तम् इति सिद्धान्ती वदति। तर्हि एते गुणाः द्रव्येषु एव वर्तन्ते, समवायसम्बन्धेन एते गुणाः द्रव्येषु वर्तन्ते। गुणाः द्रव्येषु समवायसम्बन्धेन नित्यसम्बन्धेन द्रव्येषु वर्तन्ते। तर्हि इदानीम् अत्र ये गुणाः उक्ताः तेषु संख्यापरिमाणपृथक्त्वसंयोगविभागाः एते गुणाः सर्वेषु द्रव्येषु वर्तन्ते। परत्व अपरत्वं तु मूर्तद्रव्येषु सर्वेषु वर्तते इति अस्ति। तर्हि रूपरसगन्धस्पर्श इति तु विशेषगुणः। यथा रूपम् इति कुत्र भवति इति भवती जानाति, तत्र स्पर्शः इति अग्नौ स्पर्शः भवति, उष्णस्पर्शः, जले शीतस्पर्शः भवति, गन्धे गन्धः इति तु पृथिव्यां भवति, स्पर्शः इति अग्नौ जले भवति, रसः इति तु जले भवति, रूपम् इति तु जले पृथिव्याम् अग्नौ रूपमिति भवति। संख्यापरिमाणपृथक्त्वसंयोगविभागः सर्वेषु द्रव्येषु, परत्व अपरत्वं तु मूर्तद्रव्येषु, गुरुत्वं द्रवत्वं स्नेहः इत्यादिकं वयं तत्तत्फले वयं पश्यामः कुत्र भवति इति। अस्तु, गुरुत्वं कुत्र भवति, द्रवत्वं कुत्र भवति, स्नेहः कुत्र भवति।
स्तब्धः इति तु गुणः आकाशस्य गुणः अस्ति। बुद्धिसुख इच्छादेश सुख दुःख इच्छा द्वेष प्रयत्न धर्माधर्मसंस्काराः इति तु आत्मनि एते गुणाः भवन्ति। एकक्षणं भगिनि। इति अत्र गुणस्य विवरणम्। ओके, तावत् मृदुत्व कठिनत्वयोः अवयवसंयोगविशेषरूपत्वात् इति तत्र संयोगस्य विशेषरूपम् अस्ति मृदुत्वे कठिनत्वे इति कृत्वा पृथक्तया 24 गुणेषु अनयोः योजना नास्ति। इत्युक्ते मृदुत्वं परन्तु मृदुत्वम् अस्ति किल तत्र। मृदुत्वम् इत्युक्ते संयोगे यदा संयोगे शीतलता अस्ति तदानीं मृदुत्वम् अस्ति, यदा संयोगः इतोपि तीव्ररीत्या संयोगः अस्ति तदानीं कठिनत्वम्। ओ एवम्, अस्तु। इत्युक्ते यत्र तत्र पिष्टस्य राशिः अस्ति खलु, पिष्टराशिः, दट् फ्लवर्, वीट् फ्लवर्, when you make the roti flour, right, when you want to make the chapati, that pishtarashau jalam vayam संयोजयामः। जलं यदा न्यूनं संयोजयामः तदानीं तत्र कठिनत्वम् अस्ति पिष्टराशौ। यदा अधिकं जलं स्थापयामः तदानीं तत्र इतोपि मृदुत्वम् अस्ति। अस्तु, सत्यं सत्यं। तर्हि तत्र गुणस्य अन्तर्भूतः नास्ति, गुणेषु अन्तर्भूतः नास्ति, परन्तु तत्र किं वदामः तत्र अवयवसंयोगविशेष रूपत्वात् इति उक्तम्। अवयवसंयोगे भेदाः सन्ति, कुत्रचित् कठिनत्वम् अपि भवति, कुत्रचित् मृदुत्वं भवति। अस्तु, इदानीं मम हस्तद्वयस्य संयोगः भवति। हस्तद्वयस्य संयोगः अत्रापि विशेषसंयोगः अस्ति। अत्र एतादृशसंयोगे मृदुत्वम् अस्ति, कठिनत्वम् अस्ति इति नास्ति खलु। अस्तु अस्तु। संयोगः भिन्नभिन्नरीत्या भवति। केषुचित् स्थलेषु मृदुत्वं भवति, केषुचित् स्थलेषु कठिनत्वं भवति, कुत्रचित् तदपि न भवति। सत्यं सत्यम्, अवगतम्। ओके, तर्हि इदानीम् अग्रे गच्छामः। अग्रे अस्ति कर्म। उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारगमनानि पञ्चकर्माणि इति मूलवाक्यं। कर्म विभज्यते उत्क्षेपण इति संयोगभिन्नत्वे सति संयोगसमवायिकारणं कर्मत्वजातिमत्वात् भ्रमणादीनामपि गमने अन्तर्भावात् न पञ्चत्वविरोधः। इदानीम् अत्र सः वदति, इदानीं तत्र कर्म इदानीं कर्मणः विभजनम् उत्क्षेपणम् अपक्षेपणम् आकुञ्चन प्रसारगमनानि इति अस्ति। तत्र उत्क्षेपणं नाम उपरि क्षेपणम्, अपक्षेपणं नाम नीचैः क्षेपणं, प्रसारः नाम विस्तारः, आकुञ्चनम् इत्युक्ते सङ्कोचनं, गमनम् इत्युक्ते तत्र चलनं। तर्हि इदानीं कर्मणः लक्षणं संयोगभिन्नत्वे सति संयोग असमवायिकारणं कर्म इति अत्र उक्तमस्ति। तर्हि अत्र दलद्वयं वर्तते। केवलं संयोग असमवायिकारणं कर्म इति कर्मणः लक्षणं वदामः चेत् कुत्र अतिव्याप्तिः भवति इति वयं पश्यामः चेत् तत्र संयोगे अतिव्याप्तिः भवति। किमर्थम् इति चेत् संयोगः अपि संयोगस्य असमवायिकारणमस्ति। इदानीम् अत्र मम एकं पुस्तकमस्ति, पुस्तकस्य मम हस्तस्य संयोगः अस्ति। अहं पुस्तके हस्तं स्थापयामि, तर्हि पुस्तकहस्तयोः संयोगः अस्ति। इदानीं पुस्तकहस्तयोः संयोगः यदा अस्ति तदानीं संयोगः शरीरे अपि अस्ति, यतोहि हस्तः शरीरे एव वर्तते, अतः शरीरपुस्तकयोः अपि संयोगः अस्ति। तादृशसंयोगः संयोगजसंयोगः इति वयं वदामः, संयोगजसंयोगः। तर्हि तादृशसंयोगजसंयोगं प्रति संयोगः कारणम् अस्ति। संयोगजसंयोगं प्रति संयोगः असमवायिकारणमस्ति। तर्हि कारणत्वं
तत्र कारणत्वं भिन्नभिन्नकारणत्वं वर्तते समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति कारणं त्रिविधम् अस्य विषये चर्चा अग्रे भवति अग्रे विवरणम् आयास्यति तर्हि इदानीं संयोगजसंयोगं प्रति संयोगः असमवायिकारणं सामान्यतया गुणाः एव असमवायिकारणानि भवन्ति तर्हि संयोगः इति गुणः संयोगजसंयोगं प्रति असमवायिकारणं तर्हि अस्मिन् कर्मलक्षणे संयोग असमवायिकारणम् इति एव वयं वदामः चेत् तर्हि संयोगे अतिव्याप्तिः भवति अतः अन्यद्दलं योजनीयं संयोगभिन्नत्वम् इति अपि वयं योजयामः चेत् तर्हि संयोगे अतिव्याप्तिः नास्ति यतोहि संयोगभिन्न संयोग असमवायिकारणं कर्मणः लक्षणम् इति वयं वदामः चेत् तर्हि अत्र संयोगभिन्नत्वं तु संयोगे नास्ति इति कृत्वा अतिव्याप्तिः न भवति इदानीं केवलं संयोगभिन्नत्वम् इति एव वयं वदामः संयोग असमवायिकारणत्वम् इति वयं त्यजामः चेत् किं भवति इति चेत् संयोगभिन्नत्वं तु यत्र कुत्रापि भवितुमर्हति घटे पटे यत्र कुत्रापि संयोगभिन्नत्वं भवितुमर्हति इति कृत्वा अतिव्याप्तिः भवति संयोगं विहाय अन्यत्र यत्र कुत्रापि भवितुमर्हति इति कृत्वा अतिव्याप्तिः भवति अतिव्याप्तिवारणाय संयोग असमवायिकारणत्वम् इति वयं वदामः चेत् घटे पटे इत्यादिषु संयोग असमवायिकारणत्वं नास्ति इति कृत्वा अतिव्याप्तिः न भवति तर्हि इदानीम् अत्र यद् अत्र पूर्वपक्षी पृच्छति खलु संयोगभिन्नत्वे सति संयोग असमवायिकारणं कर्म इति एकम् उक्तं तर्हि कर्मत्वजातिमत्वात् कर्मणि अपि जातिः वर्तते कर्मत्वजातिः यस्मिन् वर्तते तदेव कर्म इति अन्यत् लक्षणमपि भवितुमर्हति इदानीं पूर्वपक्षी पृच्छति ननु भ्रमणादेः अपि अतिरिक्तस्य कर्मणः सत्त्वात् पञ्च इति अनुपपन्नम् इति चेत् न भ्रमणादीनां गमने अन्तर्भावात् न पञ्चविदित्वविरोधः तर्हि इदानीं पूर्वपक्षी पृच्छति भवान् तु पञ्चकर्माणि इति उक्तवान् उत्क्षेपणम् अपक्षेपणम् आकुञ्चन प्रसार गमनानि इति उक्तवान् तर्हि इतोपि अन्यानि कर्माणि सन्ति यथा भ्रमणं रेचनं स्यन्दनम् इत्यादिकं यानि कर्माणि सन्ति तेषां का गतिः किमर्थं केवलं पञ्च एव इति वदति इति अन्यानि कर्माणि अपि सन्ति खलु इति पूर्वपक्षी पृच्छति तर्हि सिद्धान्ती वदति एतेषां सर्वेषामपि गमने एव अन्तर्भावः अस्ति इति कृते यत्र सर्वत्रापि चलनम् अस्ति इति कृत्वा तत्र गमने एव अन्तर्भावयितुं शक्नुमः अतः पृथक्तया वक्तव्यम् इति नास्ति एतेषां सर्वेषाम् अत्र एव अन्तर्भावः वर्तते इति अत्र उक्तमस्ति उत्क्षेपण अपक्षेपण आकुञ्चन प्रसार गमनानि इति अस्ति ओके भगिनी तत्र संयोगभिन्नत्वम् इति पुनः एकवारं वदति वा तदेव क्लेशः अस्ति संयोगभिन्नत्वम् इत्युक्ते संयोगात् यत्किमपि भिन्नं वर्तते संयोगात् किं भिन्नम् अस्ति यत्किमपि भिन्नं भवितुमर्हति खलु संयोगात् संयोगभिन्नत्वं संयोग इति तु तत्र संयोगगुणः तस्मात् भिन्नः यत्किमपि संयोगभिन्नत्वं द्रव्ये नास्ति वा संयोगभिन्नत्वं संयोगभिन्नत्वं द्रव्ये अस्ति गुणे अस्ति सामान्ये अस्ति सर्वत्र अस्ति खलु अतः केवलं संयोगभिन्नत्वम् इति वयं वदामः चेत् अतिव्याप्तिः भवति अस्तु अस्तु संयोगभिन्नत्वम् इति वदामः चेत् अतिव्याप्तिः भवति अतः अतिव्याप्तिवारणाय संयोग असमवायिकारणत्वम् इति वयं वदामः संयोग असमवायिकारणत्वम् इति वयं वदामः चेत् अतिव्याप्तिः न भवति यतोहि द्रव्ये संयोग असमवायिकारणत्वं नास्ति गुणे तत्र किं संयोग असमवायिकारणत्वं नास्ति गुणे तु संयोग असमवायिकारणत्वं वर्तते परन्तु इदानीं कर्मणः लक्षणं खलु कर्मणः लक्षणं सत्यं गुणे संयोग असमवायिकारणत्वं नास्ति इति कृत्वा तत्र अतिव्याप्तिः न भवति अस्तु ओके पुनः श्रोष्यामि एकवारं तत्र अस्तु अस्तु एकक्षणं भगिनि